गुरुभ्यो नमः। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ सन्नो मित्रं सन्वरुणः सन्नो भवत्ययमः सन्नो इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वामेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि विद्तं वदिष्यामि सत्यं वदिष्यामि तन्मां वदतु तद्वक्तारं वदतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः इतरैरन्वैस्तुष्टुवाङ्गसस्तनूभिः व्ययैर्देवव्यवहारो। स्वस्ति न इन्द्रो बृहस्पतिः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न याज्ञो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ तत्सवितुर्वरेण्यं पातु यज्ञायज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः पूर्वमध्याह्नादेशं नो अस्तु द्विपदे सञ्चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णम्